शृणु देवि प्रवक्ष्यामि कुञ्जिकास्तोत्रमुत्तमम्। येन मन्त्रप्रभावेण चण्डीजाप शुभो भवेत्। नाकवचम् नार्गलास्तोत्रम् कीलकम् न रहस्यकम् नासूक्तम् नापि ध्यानम् च नान्यासो न च वाचनम्। कुञ्जिकापाठमात्रेण दुर्गापाठफलम् लभेत्। अतिगुह्यतरम् देवि देवानामपि दुर्लभम्। गोपनीयम् प्रयत्नेन स्वयोनेव पार्वती। मारणम् मोहनम् वश्यम् स्तम्भनोच्चाटनादिकम् पाठमात्रेण संसिध्ये कुञ्जिकास्तोत्रमुत्तमम्। ॐ ऐं ह्रीं क्लीं चामुण्डायै विच्चे। ॐ ग्लौं हूं क्लीं जूं सः ज्वालय ज्वालय ज्वल ज्वल प्रज्वल प्रज्वल। ऐं ह्रीं क्लीं चामुण्डायै विच्चे। ज्वल हं सं लं क्षं फट् स्वाहा। नमस्ते रुद्ररूपिण्यै नमस्ते मधुमर्दिनि नमः।